नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी बियर उत्पादन मद्य विसर्ज्यात् साधारणरीत्या गवां खाद्यानि एव निर्मीयन्ते। अधुना बियर मद्य विसर्ज्यात् नूतनपरीक्षणानि पुरोगच्छन्ति। मानव विभवशेषिरूपेषु क्षीरोत्पन्नानि चर्म उत्पन्नानि भक्ष्य तैलादीनि च निर्मातुं शक्यते इति शुभवार्ता आगच्छति। एषा वार्ता बियर उत्पादकानां प्रतीक्षाजनकं भवति च। जम्मूकाश्मीर राज्ये पूञ्ज् मेखलायां भारतीय नियन्त्रणरेखाम् अतिक्राम्य पाकिस्तान राष्ट्र सैनिकाः नालिकाशस्त्रैः आक्रमणं कृतवन्तः। भारतसैनिकाः प्रत्याक्रमणं कृत्वा पाकिस्तान सैनिकान् सुशक्तं सन्देशम् अदुश्च। नीलानद्याः तीरेषु सार्धद्विशतकोटिरूप्यकाणां सिगदानं खननार्थं पद्धतिम् आविष्करोति। एतदर्थं सर्वकारः गर्गापत्रम् आमन्त्रितं च। 2 किलोमीटर् प्रदेशे 3 किलोमीटर् अधप्रदेशं यावत् खननपद्धतिः। धन्यवादः।